नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः अदादिप्रकरणपाठे अद्य 1विंशत्यधिक-द्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे अधभक्षणे इति धातोः रूपाणि लट् लकारम् आरभ्य लृट् लकारपर्यन्तं स्थाने स्थाने साधयित्वा प्रदर्शितानि। ततः अग्रे लोट् लकारम् आरभ्य अवशिष्टेषु लकारेषु रूपाणि प्रथमं वक्तव्यानि, तदनन्तरं हनहिंसागत्योः इति धातोः रूपाणि साधनीयानि वक्तव्यानि च। अधधातोः लोटि लकारे यथा लट् लकारे प्रक्रिया भवति, सा प्रक्रिया पूर्णा विधातव्या। तदनन्तरं लोट् लकारे यानि विशेषकार्याणि तानि विधातव्यानि। यथा प्रथम पुरुषैकवचने लटि किं रूपं भवति? अत्ति। अत्ति इति रूपं साधयित्वा तत्र लोटः विशेषकार्यं किमस्ति? एरुः। अनेन सूत्रेण तेः इकारस्य स्थाने उकारादेशे रूपं भवति अत्तु। किञ्च तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति सूत्रेण आशिषि अर्थे तोः स्थाने तातङ्गादेशो भवति विकल्पेन। तातङ्गादेशपक्षे रूपं भविष्यति अत्तात्। एवं रूपद्वयं। द्विवचने अत्तः इति साधयित्वा तसः स्थाने तामादेशो विधातव्यः। तस्थस्थमिपां तान्तं तामः इति सूत्रेण। लटो लङ्वत् इति सूत्रेण लोटोपि ङिद्वद् भावेन। तर्हि किं रूपं सिद्ध्यति? अत्तां। बहुवचने लड्वत् अदन्ति इति रूपं साधयित्वा एरुः इति इकारस्य उकारादेशो विधातव्यः। तेन रूपं भविष्यति अदन्तु। एवं प्रकारेण प्रथमपुरुषे त्रिषु वचनेषु रूपाणि साधितानि। अग्रे मध्यमपुरुषैकवचने यथा लटि तद्वत् अत्सि इति रूपं साधयित्वा सेः स्थाने लोटि लकारे हिः आदेशो भवति। स्यर्ह्यपि च इति सूत्रेण सेः स्थाने हौ आदेशे कृते रूपं भवति अद् हि। अत्र विशेषकार्यं वर्तते। हेः स्थाने धिः आदेशो भवति। तदर्थं सूत्रम् उपस्थाप्यते भूझल्भ्यो हेर्धिः। भूश्च झल् च इति भूझलः। तेभ्यः भूझल्भ्यः पंचमी बहुवचनं वर्तते। हेः हि शब्दस्य षष्ठ्येकवचनं स्थानी वर्तते हि। धिः धि शब्दस्य प्रथमैकवचने रूपम् आदेशो वर्तते धिः। अत्र काचन अनुवृत्तिः नास्ति। अनुवृत्तिं विनैव सूत्रस्य अर्थो निष्पद्यते। कः अर्थो भवति? होर् अर्थात् हु धातोः झलन्तेभ्यश्च। झलन्तेभ्यः अयमर्थः कुतः आगतः? सूत्रे तु झल् वर्तते, तत्र तदन्तविधिः कर्तव्यः अङ्गस्य विशेषणतया। होः हु धातुरूपात् अङ्गात्। झलः झलन्तेभ्यश्च अंगेभ्यः धातुभ्यः परस्य परस्य कस्य हेः तस्य स्थाने धीः आदेशो भवति। एवं प्रकारेण
सूत्रस्य अस्य अर्थो जातः भूर्धातोः झलन्तेभ्यश्च धातुभ्यः परस्य हेः धी आदेशो भवति। अत्र अत धातुः अस्ति झलन्तः, दकारः वर्तते झल्, अद धातुः झलन्तः, तस्मात् परः अस्ति अव्यवहित परः हि, तस्य हेः स्थाने अनेन सूत्रेण धीः आदेशो विधीयते। धौ आदेशे कृते रूपं जातम् अद् धी, सम्मेलने अद्धि इति रूपम्। आशिषि अर्थे अद् हि इत्यस्याम् अवस्थायां हेः स्थाने प्राप्तं हुझल्भ्यो हेर्धि इति सूत्रेण धी इति आदेशं बाधित्वा परत्वात् तातंग आदेशो भवति। तो ह्योस्तातंग आशिष्यन्यतरस्याम् इति सूत्रेण हेः स्थाने प्राप्तं धी इति आदेशं परत्वात् बाधित्वा तातंग आदेशो भवति। तातंग आदेशे कृते यथा प्रथम पुरुषैकवचने अत्तात् इति रूपं, तद्वत् आशिषि अर्थे मध्यम पुरुषैकवचने अपि अत्तात् इति रूपं भवति। तातंगी आदेशे कृते स्थानिबद्ध भावेन तातंगी हि बुद्धिं कृत्वा पुनः तस्य स्थाने भवतु धीः आदेशः इति न आशंकनीयः। कुतः? विप्रतिषेधे यद् बाधितं तद् बाधितमेव इति परिभाषया किं भवति? धी इति आदेशं बाधित्वा परत्वात् बाधित्वा तातंग आदेशो भवति। अतः एक बारं बाधनं जातं पुनः तस्य प्रवृत्तिर् न भवति। अतः इदं रूपद्वयं सिद्धम् अद्धि अत्तात् इति। द्विवचने थसः स्थाने तमादेशे अत्तं, बहुवचने थस्य स्थाने तादेशे अत्त, एतानि रूपाणि सिद्ध्यन्ति। उत्तम पुरुषैकवचने द्विवचने बहुवचने अपि आडागमो भवति। आडुत्तमस्य पिच्च, आडागमे अद आ मी मेह स्थाने निहि आदेशो भवति। एरुः इति प्राप्तम् उकारादेशं बाधित्वा मेर् निहि इति सूत्रेण मेह स्थाने निहि आदेशो भवति। तेन उत्तम पुरुषैकवचने रूपं सिद्ध्यति अदानी। द्विवचने वसः मसः सकारस्य नित्यङ्गितः इति लोपे अदाव अदाम इति रूपाणि सिद्ध्यन्ति। एवं च लोटि लकारे रूपाणि भवन्ति अत्तु अत्तात्, अत्ताम् अदन्तु, अद्धि अत्तात्, अत्तम् अत्त, अदानि अदाव अदाम। अग्रे लङि लकारे रूपाणि वक्तव्यानि। अत धातोः लङि लकारे अनद्यतने भूते अर्थे अनद्यतने लङ् इति सूत्रेण लङः स्थाने प्रथम पुरुषैकवचने तिवादेशे कर्तरि शप् इति शपि शपः अधिप्रभृतिभ्यः शपः इति लुकि। अडागमं बाधित्वा धातोः अजादित्वात् आडजादीनाम् इति धातोः आडागमे आ अद् सवर्णदीर्घे आटश्च इति वृद्धौ सवर्णदीर्घं प्राप्तं बाधित्वा आटश्च इति वृद्धौ आ अ अनयोः स्थाने आकारे एकादेशे आद् ति तेः इकारस्य लोपः इतश्च इति सूत्रेण इकारलोपे आद् त इति रूपम्। अत्र अप्रिक्तस्य तकारस्य एक अलरूपः प्रत्ययः वर्तते तकारः,
तस्य अपृक्त संज्ञा जाता, अप्रिक्त एकाल प्रत्ययः, तस्य अडागम विधानार्थं सूत्रम उपन्यस्यते। सूत्रम किमस्ति? अधः सर्वेषाम्। अर्थः कः भवति? अधः परस्य अप्रिक्त सार्वधातुकस्य अडागमः स्यात् सर्वमतेन। अत्र बहवः अनुवृत्तयः सन्ति। अधः इति सूत्रे पंचम एकवचनान्तम् अस्ति। अतः अधः इत्यस्य अर्थः कृतः अधः परस्य। अप्रिक्त शब्दस्य अनुवृत्तिः अस्ति, सार्वधातुकपदस्य अनुवृत्तिरस्ति। अप्रिक्त पदस्य अनुवृत्तिः कुतः अस्ति? गुणोप्रिक्ते आगमिष्यति, अग्रे आगमिष्यति सूत्रं गुणोप्रिक्ते। अस्मिन् सूत्रे अप्रिक्ते इति पदं वर्तते, तत् पदम् अत्र अनुवृत्तम्। सार्वधातुकपदस्यापि अनुवृत्तिरस्ति। कुतः? तूरुस्तु शम्यमः सार्वधातुके इति सूत्रात्। उभे अपि पदे सप्तम्यन्ते वर्तेते, अप्रिक्ते सार्वधातुके। तयोः षष्ठ्यन्ततया विपरिणामो भवति। तेन अर्थो जायते अप्रिक्त सार्वधातुकस्य। अप्रिक्त संज्ञकः सार्वधातुक संज्ञकश्च यः प्रत्ययः तस्य प्रत्ययस्य अडागमः अट् इत्यपि पदम् अनुवृत्तम् अस्ति। कस्मात् सूत्रात्? अड् गार्ग्य गालवयोः। इदं सूत्रत्रयम् अग्रे आगमिष्यति अस्मिन्नेव अदादि प्रकरणे। अट् इति पदम् अनुवृत्तम्। अट् अयम् आगमः अस्ति, तेन अर्थो जायते अडागमः भवति। सर्वमतेन सूत्रे अस्मिन् सर्वेषाम् इति पदं यद् वर्तते तस्य अर्थः अस्ति सर्वमतेन, सर्वेषां मतेन। यदि सर्वेषाम् इति पदम् अत्र उच्चारितं न स्यात् तर्हि अट् गार्ग्य गालवयोः इति सम्पूर्णस्य सूत्रस्य अनुवृत्तिः स्यात्। अतः गार्ग्य गालवयोः इति पदस्य अनुवृत्तिरत्र मा भूत्, अडागम विकल्पो मा भूत्, तदर्थम् अत्र सर्वेषाम् इति पदं दत्तं। न केवलं गार्ग्यमतेन, न केवलं गालवमतेन, अपि तु सर्वेषाम् अपि आचार्याणां ऋषीणां मतेन अयम् अडागमो भवति। अतः अडागमोऽयं नित्यः। तेन किं रूपमस्ति? आद् त इति अप्रिक्त संज्ञकः अस्ति, सार्वधातुक संज्ञकः अपि अस्ति, तिंशित् सार्वधातुकम् इत्यनेन। अप्रिक्त सार्वधातुकः प्रत्ययः वर्तते त इति, तस्य तकारस्य अडागमो भवति। अडागमश्च टित्वात् आदिः अवयवो भवति। अतः रूपं जातम् आद् अ त, सम्मेलने रूपं सिद्धम् आदत्। एवमेव अयम् अडागमः मध्यम पुरुषैकवचनेपि भविष्यति। तत्रापि सिपः इकारस्य लोपे सकारः अवशिष्यते, तस्य अप्रिक्त संज्ञा अस्ति, सार्वधातुक संज्ञकः अस्ति, अतः सकारस्यापि अडागमो भविष्यति। आद् अस् इति रूपं भवति। सम्मेलने आदस् पदान्त सकारस्य रुत्वे विसर्गे आदः इति रूपम्। अन्ये ये प्रत्ययाः सन्ति ते अप्रिक्त संज्ञकाः न सन्ति एकाल्त्वाभावात्, अतः तेषाम् अडागमो नास्ति। यथा द्विवचने आद् तस् तसः ताम् आदेशे आद् ताम् दकारस्य चर्त्वे आत्ताम्। बहुवचने आद् झि झकारस्य झोन्तः इति अन्तादेशे आद् अन्ति। सम्मेलने आदन्ति इकारस्य इतश्च इति लोपे आदन्त तकारस्य संयोगान्त लोपे आदन् इति रूपम्।
मध्यम पुरुषैकवचने रूपमुक्तमेव आदः, द्विवचने थशः स्थाने तमादेशे आत्तम, बहुवचने थस्य स्थाने तादेशे आत्त, उत्तम पुरुषैकवचने मिपः स्थाने अमादेशे तस्थस्थमिपां तान्तं तामः आदम, द्विवचने वसः सकारस्य लोपे, बहुवचने मसः सकारस्य लोपे आद्व आद्म इति रूपं सिद्ध्यति। एवं च लङि लकारे रूपाणि सिद्ध्यन्ति आदत् आत्ताम् आदन्, आदः आत्तम् आत्त, आदम आद्व आद्म। विधिलिंगी शपि शपः लुकि, यासुडागमे प्रत्ययस्य तिवादेः, यासुडागमे यासुटः सकारस्य लिंगः सलोपो नन्त्यस्य इति लोपे या इति अवशिष्यते। तस्य या इत्यस्य स्थाने अतो ययः इति सूत्रेण यादेशो अत्र न भवति, अतः परत्वाभावात्। अतः परस्य या इत्यस्य इय भवति। अत्र तु शप लुप्तः धातुः वर्तते अद्, तस्य अन्तिमः अक्षरं वर्तते, अन्तिमम् अक्षरं दकारः, अतः अकारात् परः या नास्ति, तस्मात् तस्य यादेशो न भवति। तेन रूपं भवति अद् या त, ते इकारलोपे अद्यात् इति रूपम्। एवमेव अन्यानि रूपाणि अद्यात् अद्याताम् अद्युः, अद्याः अद्यातम् अद्यात, अद्याम् अद्याव अद्याम। एवमेव आशीर्लिंगी अपि, तत्र तु शप नास्ति आर्धातुकत्वात्, अतः शपः लुकः विधिर्न भवति, यासुडागमो भवति। तत्र यासुटः सकारस्य लोपोऽपि लिंगः सलोपो नन्त्यस्य इति सूत्रेण न भवति। विधिलिंगः एव सकारस्य लोपो भवति, सार्वधातुकलिंगः। आशीर्लिंग तो आर्धातुकलिंग वर्तते, अतः यासुटः सकारलोपो नास्ति। किन्तु प्रथम पुरुषैकवचने मध्यम पुरुषैकवचने च अद् यास् त, अद् यास् स इत्यस्याम् अवस्थायां संयोगादित्वात् सकारलोपो भवति, अन्येषु प्रत्ययेषु न भवति। पदान्ते संयोगादित्वात् सकारस्य स्कोः संयोगाद्योरन्ते च इति सूत्रेण लोपो जायते। तेन रूपाणि भवन्ति आशीर्लिंगी अद्यात् अद्यास्ताम् अद्यासुः, अद्याः अद्यास्तम् अद्यास्त, अद्यासम् अद्यास्व अद्यास्म इति रूपाणि। एतदुक्तम् अधः सर्वेषाम् अधः परस्य पृक् सार्वधातुकस्य अडागमः स्यात् सर्वमतेन आदत् आत्ताम् आदन् आदः आत्तम् आत्त आदम् आद्व आद्म, अद्यात् अद्याताम् अद्युः विधिलिंगः रूपाणि, अद्यात् अद्यास्ताम् अद्यासुः आशीर्लिंगः रूपाणि। अग्रे लुङि लकारे लुङि लकारे विशेष कार्यमस्ति। किं? लुङ् सनूर् घस्लृ, अनेन सूत्रेण अधः स्थाने घस्लादेशो भवति। अत्र सूत्रे पदद्वयं वर्तते। लुङ् सनोः इति सप्तमी द्विवचनान्तम्, घस्लि इति लुप्त प्रथमैकवचनान्तम्। अधः इति पदम् अनुवृत्तम्, अधो जग्धिर्ल्यप्तिक् इति सूत्रात्। यथा लिट्यन्यतरस्याम् इति सूत्रेऽपि अनुवृत्तं, तथैव अत्रापि। तेन सूत्रस्य अर्थो भवति अधो घस्लृ स्यात् लुङि सनि च। लुङि लकारे सनि प्रत्यये च परे अधः धातोः स्थाने घस्लृ इति लृदित् आदेशो भवति। लिटि लकारे तु विकल्पेन भवति, अत्र नित्यम् अस्ति। तेन लुङि लकारे घस् धातोः रूपाणि प्रचलन्ति। अधातोः लुङि, लुङः स्थाने लुङ् सन्दोर् घस्लि इति घस्लादेशे, अडागमे
लुङः स्थाने प्रथम पुरुषैकवचने तिवादेशे अद घस ति चिली लुङि इति चिलौ चिलेः स्थाने चिलेः सिच् इति प्राप्तं सिजादेशं बाधित्वा धातोः लृदित्वात् अङ्गादेशो भवति। सूत्रमस्ति पुषादि द्युताद्य लृदितः परस्मैपदेषु परस्मैपदं वर्तते, अतः अङ्गादेशो भवति। अङि अनुबन्धलोपे अकारः शिष्यते, अघस् अ ति तेः इकारलोपे अघस् अ त। अङः निषेधो अस्ति, अङि परे उपधालोपस्य निषेधः कृतः वर्तते सूत्रे। अनङि इति पदेन गम हन जन खन घशां लोपः किङित्यनङि, अङि तु न, तत्र अङि परे उपधालोपो न भवति। यद्यपि प्रत्ययः अजादिः अस्ति, ङित् अस्ति, तथापि अनङि इति प्रतिषेधात् नास्ति उपधालोपः, अतः तेः इकारलोपे वर्णसम्मेलने रूपं सिद्ध्यति आघासात्। एवमेव अन्यानि रूपाणि भवन्ति। लुङि लकारे आघासात् आघासताम् आघासन् आघासः आघासतम् आघासत आघासम् आघासाव आघासाम। लृङि लकारे अधातोः रूपाणि यथा लृटि उक्तानि तथैव अत्र विशेषः अस्ति। धातोः आडागमः आटश्च इति वृद्धिः। तेः इकारस्य सेः इकारस्य अन्तेः इकारस्य च लोपः तेन लृङि लकारे रूपाणि भवन्ति। आत्स्यत् आत्स्यताम् आत्स्यन् आत्स्यः आत्स्यतम् आत्स्यत आत्स्यम् आत्स्याव आत्स्याम। एवं प्रकारेण अदधातोः सर्वेषु लकारेषु रूपाणि यथास्थानं साधयित्वा प्रदर्शितानि। अग्रे द्वितीयः धातुरस्ति अस्य प्रकरणस्य हन धातुः। हन हिंसा गत्योः, हिंसायाम् अर्थे गतौ च अर्थे अयं धातुरस्ति। यथा अधातोः रूपाणि साधितानि तथैव अस्यापि धातोः सार्वधातुकेषु लकारेषु शपः अधिप्रभृतिभ्यः सपः इति लुग् भवति। हन् धातोः वर्तमाने काले लटि लकारे लटः स्थाने प्रथम पुरुषैकवचने तिवादेशे कर्तरि शप इति शपि शपः अधिप्रभृतिभ्यः शपः इति लुकि। किं रूपम् अवशिष्टं? हन्ति, सिद्धं रूपं हन्ति। हन्ति इति रूपं सिद्धम्। किमपि अन्यदपि कार्यं करणीयम् अस्ति। हन्ति इति रूपं यत् साधितं तत् किमपि अन्यमपि कार्यम् अस्ति। हनः नकारः अपदान्तो वर्तते, तेन नश्चापदान्तस्य झलि इति अनुस्वारो भवति। तस्य अनुस्वारस्य यै परसवर्णः इति परसवर्णो भवति। अनुस्वारस्य परसवर्णः तवर्गपञ्चमः नकार एव भवति, अतः रूपं सिद्ध्यति हन्ति। नकारस्य अनुस्वारे परसवर्णे हन्ति इति रूपं सिद्धम्। प्रणिहन्ति, हन्ति इत्यत्र नि इति उपसर्गयोगे निहन्ति, निहन्ति इत्यत्र प्र इति उपसर्गयोगे प्रनिहन्ति। अत्र प्र इति उपसर्गे णत्वनिमित्तं वर्तते रेफः, तस्मात् परः यः निः तस्य नेर्नकारस्य णत्वं भवति। स्मर्यते सूत्रं
नेर गद नद पत पद भूमा स्यति हंति याति वाति द्राति साति वपति वहति शाम्यति चिनोति देग्धिषु च प्राणायामो भवति सूत्रोच्चारणेन योगाभ्यासस्य आवश्यकता नास्ति सूत्राणि उच्चारयन्तु प्राणायामो भविष्यति नेर्नकारस्य हन्तौ परे णत्वं भवति णत्वे कृते रूपं भवति प्रणिहन्ति द्विवचने लटः स्थाने तस् आदेशे शपि शपो लुकि हन् तस् इत्यत्र धातोः नकारस्य लोपार्थं सूत्रम् उपन्यस्यते अत्र नकारस्य लोपो विधास्यते तदर्थं सूत्रमस्ति किमस्ति अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति अनेन सूत्रेण किं भवति अनुनासिकान्तस्य धातोः अन्त्यस्य अनुनासिकस्य लोपो भवति सूत्रार्थः कः अस्ति सूत्रार्थकरणात् प्राक् पदानि अन्वेषणीयानि कानि पदानि सन्ति अनुदात्तोपदेशवनतितनोत्यादीनाम् इति एकं पदं षष्ठी बहुवचनान्तं समस्तम् अनुनासिकलोपो अत्र पदद्वयं वर्तते अनुनासिक इति लुप्त षष्ठीकं पृथक् पदं तस्य प्रयोजनं वक्ष्यति आचार्यः लोपः इति प्रथमैकवचनान्तं झलि सप्तम एकवचनान्तं किङिति इति सप्तम एकवचनान्तं झलि इति विशेषणं किङिति इत्यस्य अतस्तत्र तदादिविधिः अतः अर्थो जायते झलि किङति झलादौ कितिङिति प्रत्यये परतः झलादौ कितिङिति प्रत्यये परतः किं भवति लोपो भवति कस्य लोपो भवति अलोन्त्यस्य इति परिभाषया यस्य लोपो निर्दिष्टः तस्य अन्त्यस्य भवति अनुनासिक इति पदस्य अन्वयः कुत्र वर्तते अनुदात्तोपदेश वनतितनोत्यादीनाम् इत्यत्र वनतिं विहाय अनुदात्तोपदेश इत्यनेन सह तनोत्यादि इत्यनेन च सह वनति इत्यनेन सह नास्ति उपयोगः यतः वनधातुः अनुनासिकान्त एव अस्ति नकारान्तः नकारः वर्तते अनुनासिकवर्णः तो वनधातुः अस्ति अनुनासिकान्त एव अतः व्यावर्त्याभावात् तस्य विशेषणम् अनुनासिक इति पदं नास्ति केषां विशेषणम् अस्ति अनुदात्तोपदेशानां विशेषणे तदन्तविधिर्भवति अतः अनुनासिक अर्थात अनुनासिकान्तानाम् अनुदात्तोपदेशानां के धातवः सन्ति अनुनासिकान्ताः अनुदात्तोपदेशाः नकारान्तेषु नास्ति ञकारान्तेषु नास्ति णकारान्तेषु नास्ति नकारान्तेषु द्वौ धातु वर्तेते मन्य शन विकरणः मन धातुः हन् मन्य हन्नाप एकः मन धातुः दैवादिकः अपरः हन धातुः हनंसा गत्योः अयमेव धातुः अन्ये मकारान्ताः सन्ति पञ्च गम नम यम रम एते चत्वारः पञ्च नहीं चत्वारः धातवः सन्ति मकारान्ताः अनुदात्तोपदेशाः एवं च आहत्य षड् धातवः अनुदात्तोपदेशाः सन्ति अनुनासिकान्ताः अनुनासिकान्ताः अनुदात्तोपदेशाः धातवः कति सन्ति षडेव किञ्च तनोत्यादीनां तनोत्यादयः दश धातवः सन्ति तनोत्यादिगणे पठिताः
तनुविस्तारे इत्यादयः 10 धातवः सन्ति। तेषु 10सु अनुनासिकान्तः एको नास्ति डुक्रियकरणे इति। स अनुनासिकान्तो नास्ति। अन्ये सर्वे यद्यपि अनुनासिकान्ताः सन्ति, परन्तु अत्र तनोत्यादि शब्देन अष्टानाम् एव ग्रहणं वर्तते, नवमस्य ग्रहणं नास्ति। नवमः कः? षणु धातुः, तस्य ग्रहणं कुतो न? तो यतो हि तस्य जनसनखनां संझलोः इति सूत्रेण आत्वं विधास्यति नकारलोपं बाधित्वा, अतः अत्र तस्य ग्रहणं नास्ति। एवं च 8 धातवः सन्ति तनोत्यादयः, एते अनुनासिकान्ताः। तेन सूत्रस्य अस्य अर्थो जातः उक्तम् अनुनासिकेति लुप्तषष्ठीकं बनति तरेषां विशेषणं, बनति धातुं विहाय अन्येषां विशेषणम्। अर्थो जातः अनुनासिकान्तानाम् येषाम्, येषां केषाम्? अनुदात्तोपदेशानां तनोत्यादीनां च किंच वनतेश्च लोपः स्यात्। कस्य लोपो भवति? अलोन्त्यस्य इति परिभाषया अन्त्यस्य अनुनासिकस्य लोपो भवति। कुत्र? जलादौ किङ् इति परे। अत्र हन् तस् इत्यत्र झलादिः ङित् वर्तते तस्। झलादिः अस्ति, तकारादिः ङित्, ङिद्वद् भावः अस्ति। सार्वधातुकमपित्, अपित् सार्वधातुकं ङिद्वत्। पिप् तु पित् अस्ति, अतः तस्य ङिद्वद् भावो नास्ति, तस्य अपित् वर्तते, अपित्वात् अस्य ङिद्वद् भावः अस्ति। ङित् झलादिः वर्तते तस्, तस्मिन् परे अनुनासिकान्तः अनुदात्तोपदेशः धातुः वर्तते हन धातुः। अस्य हन धातोः नकारस्य लोपो भवति। नकारलोपे कृते रूपं जातं ह तस्, सकारस्य रूपे विसर्गे हतः इति रूपं सिद्धम्। एवं च प्रथम पुरुष एकवचने हन्ति, प्रथम पुरुष द्विवचने हतः इति रूपद्वयं लटि लकारे साधितम्। अग्रे रूप साधनिकायां प्रक्रियायां कश्चन समयः अपेक्ष्यते घ्रन्ति इति रूप साधनेपि। अतः अद्य अत्रैव पाठः विरामं गच्छतु। ओम शान्ति शान्ति शान्ति।